मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। पुनरेकवारं तत्र अहं यथासङ्ख्यमनुदेशः समानाम् इति सूत्रस्य पाठं कृतवान्, परन्तु तस्य रेकार्ड् नाभवत्। पुनरेकवारं कृत्वा अग्रे गच्छामि। तत्र यवलपरे यवलावा इति वक्तव्यम् इत्यस्ति वार्तिकः। अर्थात् यकारपरके हकारे यदि भवति, एवं वकारपरकहकारे सति लकारपरकहकारे सति च पूर्वोक्तम् अर्थात् मकारस्य मकारः इत्यादि, अर्थात् यकारस्य यकारः, वकारस्य वकारः, लकारस्य लकारः इति भवति इत्यभिप्रायः। तत्र उदाहरणं भवति किं ह्यः इति। किं ह्यः इत्यवस्थायां किम् इत्यत्र विद्यमानमकारस्य ह्यः इति यकारपरकहकारस्य सत्वात् तत्र मकारस्य यकारः अनुनासिकः एव भवति। कुतः पूर्वमेव उक्तं वर्तते, अनुनासिक अननुनासिकभेदेन यवला द्विधा इति। तथा च यकारः अनुनासिकभूतयकारः एव आगत्य तत्र किञ् ह्यः, एवं किम् ह्वलयति इत्यवस्थायां किम् ह्वलयति, किम् ह्लादयति इत्यवस्थायां किल् ह्लादयति इत्यादि रूपाणि भवन्ति। यदि तत्र अनुनासिकः न भवति तदा किम् इति मकार एव, मकार इति न, मोनुस्वारः इति मकारस्य अनुस्वारः भवति इत्यभिप्रायः। अवगतं खलु अभिप्रायः? भवतु। अनन्तरम् अत्र इदानीं कश्चन प्रश्नः, किम् इदानीं यवलपरे यवलावा इत्युक्तवन्तः। अर्थात् यदि यवलपरे यवलावा इत्युच्यते तर्हि किम् ह्वलयति इत्यत्र वकारपरकहकारे सत्यपि यकारः एव स्यात् इति प्रश्ने, अर्थात् मकारस्य यकारः स्यादिति प्रश्ने कृते तत्र वक्ति भोः तथा न भवति इति। तथा न भवति। कुतः इत्युक्ते तत्र किञ्चित् सूत्रं वर्तते, यथासङ्ख्यमनुदेशः समानाम् इति। यथासङ्ख्यमनुदेशः समानम्। अत्र यथासङ्ख्यम् अनुदेशः समानाम् इति त्रिपदात्मकं सूत्रमिदं। त्रीणि पदानि भवन्ति अस्मिन् सूत्रे। अत्र प्रथमं तावत् यथासङ्ख्यम् इति पदं विद्यते। यथासङ्ख्यम् इत्यस्य इदं विग्रहवाक्यं भवति। किमित्युक्ते सङ्ख्याम् अनतिक्रम्य यथासङ्ख्यम् इति। सङ्ख्याम् अनतिक्रम्य यथासङ्ख्यम् इति। तथा च सङ्ख्याम् अनतिक्रम्य इत्युक्तत्वात् अत्र यथासङ्ख्यम् अर्थात् सङ्ख्याम् अनतिक्रम्य इत्यभिप्राय, अर्थात् सङ्ख्या द्वित्र्यादिरूपा तया उद्देश्यादिः सम्बध्यते। यवलानां क्रमवैपरीत्येन विधाने अपि त्रिसङ्ख्याकयवलानां त्रिसङ्ख्याकयवलपरहकारैः सम्बन्धः जाते एव इदं भवति इति। तत्र यकारस्य अर्थात् यकारपरकहकारे सति तदा यकार एव भवति, वकारपरकहकारे सति वकार एव भवति इत्यादि रूपेण इति ज्ञातव्यम् इति। तत्र एवं यथासङ्ख्यम् अनुदेशः इत्यस्ति। अनुदेशः इत्यस्य विधानम् इत्यर्थः। अनुदेशः नाम विधानम्। अतिदिश्यते असौ इति अनुदेशः इति कर्मणि घञ् प्रत्ययः भवति तत्र।
दिश धातोः तथा च अनुदेशः इति भवति। तत्र समानाम् इत्यस्ति। तथा च सूत्रस्य अयम् अभिप्रायः भवति यथासङ्ख्यसूत्रे समसम्बन्धी विधिः, विधिः नाम अनुदेशः इत्यनेन लब्धः वर्तते। विधिः यथासङ्ख्यं स्यात् इति। यथासङ्ख्यम् इति सूत्रे एव वर्तते। यथासङ्ख्यं भवति, संख्याम् अनतिक्रम्य भवति इत्यभिप्रायः। तत्र समानाम् इति पदं वर्तते। समानाम् इति यत् पदं वर्तते तत्र षष्ठीविभक्तिः श्रूयते। षष्ठीविभक्ति यथासङ्ख्य इति सूत्रे समानाम् इति षष्ट्यन्तं पदं वर्तते। अत्र प्रश्नः उदेति यत् समानाम् इति षष्ठी वर्तते, केन सूत्रेण तत्र षष्ठीकृता वर्तते इति। तत्र सूत्रद्वयेन षष्ठीकर्तुं शक्यते। कर्तृकर्मणोः कृति इति किञ्चित् सूत्रं वर्तते, तेनापि षष्ठीकर्तुं शक्यते। एवमेव षष्ठीशेषे इति अपरं सूत्रं वर्तते, तेनापि तत्र षष्ठीकर्तुं शक्यते। अत्र केन सूत्रेण षष्ठी विहिता इति। अत्र कर्तृकर्मणोः कृति इति षष्ठी विहिता इति वक्तुं न शक्यते। कुतः इत्युक्ते यदि अत्र कर्मणि षष्ठी स्वीक्रियेत, अर्थात् कर्तृकर्मणोः कृति इति सूत्रेण कर्मार्थे एव षष्ठी भवति। तत्र तस्य उदाहरणं तु अहं पूर्वम् उक्तवान्। यथा जगतः स्रष्टा कृष्णः इति वदामः। जगतः स्रष्टा कृष्णः इति, विष्णुः इति। तदा जगतः स्रष्टा इत्यत्र स्रष्टा नाम सृष्टिकर्ता इत्यर्थः। तथा च सृष्टिकर्ता नाम तादृशकर्तुः क्रियया, सृष्टिरूपक्रियया, क्रियायाः कर्म किं भवति? जगद्भवति, जगद्भवति। तथा च जगत् भवति इति जगतः कर्मत्वात् द्वितीया प्राप्ता, परन्तु तत्र कर्मार्थे एव षष्ठी भवति इति तत्र कारकप्रकरणे उच्यते। किमर्थं षष्ठी इत्यादि तत्र पश्यामः, परन्तु कर्मार्थे एव षष्ठी इति तत्र जगतः इति षष्ठी भवति। तथा च शाब्दबोधः कथं भवति तदा? जगत्कर्मकसृष्टिकर्ता कृष्णः इति भवति। एवं खलु? जगत्कर्मकसृष्टिकर्ता कृष्णः इति भवति। एवम् अत्रापि यदि समानाम् इत्यत्र यथासङ्ख्यसूत्रे कर्तृकर्मणोः कृति इति सूत्रेण यदि षष्ठी इति वदामः तर्हि किं स्यात्? समकर्मकविधिः इति स्यात्। समकर्मकविधानं, यत्र समकर्मकविधानं भवति तत्र यथासङ्ख्यं स्यात् इति स्यात्। एवं सति तदा किं स्यात्? एकत्र अव्यवस्था स्यात्। कुत्र इत्युक्ते इदानीम् उदाहरणार्थं समूलाकृतजीवेषु हञ् कृञ् ग्रहः इति सूत्रं वर्तते। तद्धितप्रकरणे आयाति इदं सूत्रं। तत्र समूलाकृतजीवेषु हञ् कृञ् ग्रहः इति। तत्र किं करोति? नमुल् इति कश्चन प्रत्ययः विधीयते। तत्र नमुल् इति प्रत्ययः। तत्र कथं प्रत्ययः इष्यते इत्युक्ते समूल इत्युपपदे हन् धातोः नमुल् प्रत्ययः, एवम् आकृत इति उपपदे कृञ् धातोः नमुल् प्रत्ययः, जीव इति उपपदे ग्रह धातोः नमुल् प्रत्ययः इत्येवं रीत्या नमुल् प्रत्ययः तत्र इष्यते। परन्तु इदानीं भवदुक्तरीत्या सूत्रार्थः कथं सम्पन्नः? समसम्बन्धी इति नास्ति, समकर्मकविधिः यथासङ्ख्यं स्यात् इति। समकर्मकविधिः नाम अत्र
अत्र सूत्रे अर्थात समूलाकृतजीवेषु हन्यकृञ्ग्रहः इति सूत्रे कस्य विधानं क्रियते? नमुल् इति प्रत्ययस्य विधानं क्रियते। तथा च विधाता कः अर्थात विधिरूपक्रियायां कर्ता कः इत्युक्ते महर्षि पाणिनिः। एवञ्च तत्र कर्म किं भवति इत्युक्ते कर्म नमुल् प्रत्ययः भवति। तथा च नमुल् कर्मक विधानम् इति भवति। अत्रापि किमुच्यते? समकर्मक विधिः यथासङ्ख्यं स्यात् इति। परन्तु नमुल् कर्मक विधिः यथासङ्ख्यं स्यात् इत्युक्ते अत्र किं स्यात्? तदा नमुल् इति एक एव प्रत्ययः वर्तते, एक एव। परन्तु तत्र उद्देश्याः तावत् त्रयः, त्रीणि पदानि उद्देश्यानि सन्ति तत्र खन् कृञ् ग्रहः इति। तथा च नमुल् प्रत्ययः एकमात्रं वर्तते, परन्तु उद्देश्यानि तावत् त्रीणि पदानि सन्ति। तथा च तत्र यथासङ्ख्यं नास्ति इति कृत्वा तत्र यथा कथमपि नमुल् प्रत्ययः स्यात्। यथा कथमपि अर्थात् यथा कथमपि इत्युक्ते समूल इत्युपपदे हन् धातोः नमुल् प्रत्ययः इष्यते अस्माभिः, परन्तु कृञ् धातोः समूल इत्युपपदे अपि नमुल् प्रत्ययः स्यात्। एवं आकृत इत्युपपदे सति ग्रह धातोः नमुल् प्रत्ययः स्यात् इत्यादि रूपेण अव्यवस्था संजायेत। अतः अत्र कर्तृकर्मणोः कृति इति सूत्रेण कः षष्ठी आगता इति न वक्तव्यं। तत्र षष्ठी कर्तृकर्मणो कृति इति न, अपि तु समानाम् इत्यत्र षष्ठी, अपि तु तत्र किमिति षष्ठीशेषे इति सूत्रेण षष्ठी आगता इति वक्तव्या। तदा इदानीं पूर्वोक्त समस्या नास्ति। कुतः इत्युक्ते षष्ठीशेषे इत्यत्र कस्मिन् अर्थे तत्र षष्ठी भवति इत्युक्ते सम्बन्धार्थे। शेषे नाम सम्बन्धे अर्थे तत्र षष्ठी भवति इत्यभिप्रायः। तथा च इदानीं कीदृश अर्थः सम्पद्यते इत्युक्ते समानाम् इत्यत्र षष्ठी सम्बन्धार्थे विद्यते इति कृत्वा समसम्बन्धी विधिः इति सूत्रार्थः सम्पद्यते। तथा च समसम्बन्धी विधिः यथासङ्ख्यं स्यात् इति। तथा च समसम्बन्धी विधिः नाम अत्र समसम्बन्धी विधिः नाम सम्बन्धः विधेयतया एव नास्ति नियमः, अपि तु उद्देश्यतया अर्थात् हञ् कृञ् ग्रह एतेषाम् उद्दिश्य समूल आकृत जीव इति पदानां यथासङ्ख्येन उद्दिश्य विधिः नमुल् प्रत्ययः विधीयते। तथा च उद्देश्यतया सम्बन्धः इदानीम् अस्ति खलु, नास्ति तत्र क्लेशः। अतः समानाम् इति सम्बन्ध सामान्ये षष्ठी एवञ्च समूल आकृत जीव इति उपपदानां हञ् कृञ् ग्रह इति धातूनां समसङ्ख्यानाम् उपादानेन एकस्य प्रत्ययस्य विधिः अपि समसङ्ख्याकविधिः एव भवति। तथा च तत्र इदानीं नमुल् प्रत्ययः समूल इत्युपपदे एव हन् धातोः भवति। एवं आकृत इत्युपपदे एव कृञ् धातोः भवति। एवं जीव इत्युपपदे एव ग्रह धातोः नमुल् प्रत्ययः भवति इति सर्वं साधु संगच्छते। अतः तत्र समानाम् इत्यत्र कस्मिन् अर्थे सम्बन्धार्थे षष्ठीशेषे इति सूत्रेण सम्बन्धार्थे एव तत्र षष्ठी आगता इति वक्तव्या। एवं भवतु। तस्य उदाहरणं तावत् पूर्वमेव दृष्टवन्तः। किं ह्यः क्यों ह्यः एवं क्यों ह्वलयति किं ह्वलयति इत्यादि। अग्रे सूत्रं वर्तते न परे नः इति। न परे नः
अत्र नपरे नः हेमपरे वा इति सूत्रेण हे इत्यनुवर्तते, हे इति वा इत्यप्यनुवर्तते। तथा च म इति च अनुवर्तते, हेमपरे वा इत्यत्र म इत्यपि अनुवर्तते, म इति मोनुस्वारः इति सूत्रेण। तथा च सूत्रार्थः एवं सम्पद्यते। इदानीं नपरे इति तु तत्र म इति नानुवर्तते, नः इत्येव वर्तते खलु अत्र। तथा च तत्र किं भवति, नपरे हकारे परे मस्य, मस्य इति अवश्यम् अनुवर्तनं कर्तव्यं, मस्य नः स्याद् वा इति। किम् हृनुते इत्यस्ति, तत्र विशेषः नास्ति, किम् हृनुते इत्यस्ति। किम् इत्यत्र मकारस्य नकारः भवति कदा, नपरे हकारे परे, नपरक हकारे परे, तदा मकारस्य नकारः इति। तथा च किन् हृनुते इति भवति। यदा तु तत्र विकल्पः इत्युक्तत्वात् यदा तु न भवति नकारः, तदा मोनुस्वारः इति सूत्रेण अनुस्वारः आगत्य किं हृनुते इति रूपं सिद्ध्यति इत्यभिप्रायः। एवं ङ्णोः कुक्टुक्षरी, ङ्णोः कुक्टुक्षरी अर्थात् ङ्णोः इत्यत्रापि किं क्रियते, हेमपरे वा इत्यतः वा इत्यनुवर्तते। कुक् च टुक् च कुक्टुकौ, कुक् च टुक् च इति कुक्टुकौ इति भवति यद्यपि, परन्तु अत्र समाहारद्वन्द्वः आश्रियते। कुक् च टुक् च एतयोः समाहारः कुक्टुक् इति भवति। ङ्णोः इति तु ङ च ण च ङ्णौ, तयोः ङ्णोः इति। एवञ्च सूत्रार्थः इदानीम् एवं भवति, ङकार णकारयोः कुकु टुकु आगमौ स्तः वा शरि, विकल्पेन शरिपरे इति, शरि इति सूत्रे एव वर्तते। तथा च तस्य कुकु टुकु इत्यत्र कुकु इत्यत्रापि कित् वर्तते, एवं टुकु इत्यत्रापि टुक् कित् वर्तते। तथा च कित्वात् कुत्र भवति आगमः, पूर्वमेव सूत्रम् आगतं। किं सूत्रं तत् स्मर्यते वा? आगमविधाने किञ्चित् सूत्रम् उक्तं वर्तते पूर्वमेव, स्मर्यते वा? आद्यन्तौ टकितौ इति। तत्र कित्वात् अन्त्यस्य अवयवः भवति, सत्यं खलु? अन्त्यावयवः भवति तदा। तथा च अन्त्यावयवः भवति इति कृत्वा तत्र उदाहरणं पश्यतु। उदाहरणं प्राङ् षष्ठः इत्यस्ति। प्राङ् षष्ठः, प्राङ् इत्यत्र ङकारः वर्तते, ङकारः। तथा च ङकारः इत्युक्तत्वात् ङकार णकारयोः इत्युक्तत्वात् तत्र ङकारः वर्तते इति कृत्वा तत्र कुक् आगमः। अत्रापि यथासङ्ख्यमनुदेशः समानम् इति सूत्रं प्रवर्तते। ङकारस्य कुक् आगमः, णकारस्य टुक् आगमः। तथा च ङकारः वर्तते इति कृत्वा तत्र किं भवति, ङकारस्य कुक् इति आगमः। कुक् इत्यत्र ककारः इत् उकारः उच्चारणार्थः। तथा च प्राङ्क् षष्ठः इति भवति, प्राङ्क् षष्ठः इति। एवमेव सुगुण् षष्ठः इत्यस्ति। सुगुण् इत्यत्र टुक् आगमः भवति, तदा ककारः इत् भवति, उकारः उच्चारणार्थः। तथा च सुगुणुट् षष्ठः इति भवति, सुगुणुट् षष्ठः इति। एवञ्च तत्र किञ्चित् कश्चन वार्तिकः वर्तते। चयो द्वितीयाः शरि पौष्करसादेः इति वाच्यम् इति। पौष्करसादे कश्चन पौष्करसादिः इति कश्चन आचार्यः गुरुः वर्तते। तस्य स्मरणं कृत्वा वदति, चयो द्वितीयाः, चैवर्णानां द्वितीयाक्षरः भवति, द्वितीयाक्षरं भवति पौष्करसादिमते इत्यभिप्रायः। तथा च पौष्करसादि आचार्यः तदा किं भवति, प्राङ्क् इत्यत्र प्राङ्क् इति यद्वर्तते क इति, स क इति तु
वर्णः प्राङ् क इत्यत्र चैवर्णः वर्तते। चैवर्णस्य सत्वात् तत्र किं भवति, चैवर्णसत्वात् तत्र द्वितीयाक्षरं भवति। द्वितीयाक्षरं नाम प्राङ् क इत्यत्र प्रथमाक्षरं वर्तते, तस्य द्वितीयं नाम प्राङ् ख इति भवति। प्राङ् ख इति प्राङ् ख षष्ठः इति रूपं भवति। तत्र विकल्पः पौष्करसादिमते यदि भवति चेत् प्राङ् ख षष्ठः इति रूपं भवति। नो चेत् तत्र पूर्वोक्तरीत्या खकारः एव तिष्ठति। सः खकारः कीदृशः इत्युक्ते ककार एव तिष्ठति, षष्ठः इत्यत्र षकारः वर्तते इति कृत्वा कषयोर्योगे क्षः तथा च क्ष इति भवति, तथा च प्राङ्षष्ठः इति रूपं। नो चेत् द्वितीयाक्षरं यदि भवति तदा प्राङ्ख षष्ठः इति रूपं सिद्ध्यति इत्यभिप्रायः। अवगतं वा? एवञ्च तत्र सर्वत्रापि एवमेव सुगुणुट् षष्ठः इत्यत्रापि सुगुणुट् षष्ठः, तत्र सुगुणुट् इति द्वितीयवर्णः यदि भवति सुगुणुट् षष्ठः इति रूपं भवति। नो चेत् सुगुणुट् षष्ठः इत्येव तिष्ठति इत्यभिप्रायः। अवगतं वा? एवं तत्र एतावत् अलम् इति मन्ये। अनन्तरं पाठं कुर्मः। किं भोः? भवतु, अनन्तरं कुर्मः। श्वः कुर्मः। अद्य चिन्तनं वक्तुं शक्यते चेत् सायाह्ने अहं मम उपन्यासादिकं नास्ति अद्यापि चिन्तनं वक्तुं शक्यते। यदि भवतः चिन्तनं दृष्टवन्तश्चेत् तदा मां प्रति काल् करोतु। भवतु। व्यासाय भवनाशाय हरये नमः।